हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनूरघोरा पापकाशिनी तया न सन्वासन्तमया गिरिसन्ताभिचाकशीः जामिकुं गिरिसन्तहस्ते बिभर्गस्तवे शिवाङ्गिरितृतां कुरु माहि गुंसीः पुरुगं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिगत अहिंस सर्वाञ्जं भयन्त सर्वासु जातु धान्यो धराजीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेन गुं रुद्रा अविदो दिक्षुश्रिताः सहस्रसो वैकागुं हेडयीमहे असौजोपशर्पतिर्नीलग्रीवो विलोहितः उतेनङ्गोपा अदृशन्नदृशन्नुत आर्जः सदृशो मृडजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीडुके अथो जे अश्रुत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनुस्तमुभयो राज्ञो जाश्चते हस्तैकवः पराता भगवो पप विजन्धनुः कपर्दिनो विशल्यो बाणवाम् उत अनेशन्यसृजायिकवाभुरशिनिगङ्गतिः जाते हेतृमेढुष्टमहस्ते बभूवते धनुः तयास्मान् परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथो जैकुदिस्तवारे अस्मन्निधेहितम् अवतत धनुष्पगुं सहस्राक्षसते खुदे निशीलशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो पदेः पितरं मोतमातरं मानः प्रियासन्वो रुद्ररीरिकः मानस्तोकेतनये मान आयुगिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनोपधीरः विग्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेनानां पतये नमो नमो होशेते जगतां पतये नमो नमो रुद्राया ततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्ये वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तरे वारिवस्कृतौ योगदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दते पतीनां पतये नमो नमः कृष्णाय तया धावते सतुनां पतये नमो नमः सहमानाय निव्याधिन आभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण अधिपतिस्कराणां पतये नमो नमः श्रीकायभ्यो जिगागुंसद्भ्यो मुश्रितां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उषेकिरे गिरिचराय कुलुञ्चानां पतये नमो नमः एकुमभ्यो धन्वायभ्य च वो नमो नमः आतन्वानेभ्यः प्रतिधरानेभ्य च वो नमो नमः आयचद्भ्यो सद्भ्य च वो नमो नमो विसृजद्भ्यो विद्यद्भ्य च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्य च वो नमो नमः शयानेभ्य आसीनेभ्य च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्य च वो नमो नमः सभाभ्यः सभापतिभ्य च वो नमो नमो स्वेभ्यो स्वपतिभ्य च वो नमो नमः आभ्यादिनेभ्यो विविधन्तीभ्य च वो नमो नमः उगणाभ्य श्रीगुंहतीभ्य च वो नमो नमो गणेभ्यो गणपतिभ्य च वो नमो नमो राधेभ्यो व्रातपतिभ्य च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्य च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्य च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रतिभ्यो अर्धेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो मध्यो अर्भकेभ्यश्च वो नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निगादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो वीडुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृदे च नमो ग्राय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय चेभ्याय च नमः ऊर्म्याय चावसन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भ्याय च नमो जगन्याय च वदन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च सेम्याय च नमः श्लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशवेणाय च सुरताय च नमः शूराय चाववेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च कुधिमते च नमः तीक्ष्णे स्रवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वीर्याय च तप्याय च नमो वेग्याय च विद्युत्याय च नमो वर्ग्याय च वार्ग्याय च नमो वात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दोरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्रणाय च नमस्तीर्थाय च कूल्याय च नमः षष्ठ्याय च पेन्याय च नमः सिकत्याय च प्रवाजाय च नमः एकोंशिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपत्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेजाय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गवरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुर्माणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः एकोकृभ्यो धनुष्कृभ्य च वो नमो नमो वः गिरिकेभ्यो देवानागुं हृदये नमो नमो विचिन्वत्केभ्यो नमो विक्षणत्केभ्यो नमः आनिहतेभ्यः द्रावे अन्धसस्पदे तदिन्द्रनीललोहित आसां प्रजानां मेघां पशूनां मा भीर्मा रोमोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिनय च यद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाहा भेगजी शिवा रुतस्य भेगजी तया नो मृड्जीवसे परिनो रुद्रस्य हेतिर्वृणतु परत्वे खस्य दुर्मतिर्घायोः अवस्थिराम घवभ्यस्त्वनुखमीढस्तोकाय तनयाय मृड वीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आय धन्निधाय कृतिं वसान आचर पिनाकं विवृतागहि विगिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयोन्यमस्मन्यो पन्तुताः सहस्राणि सहस्रतो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेकागुं सहस्रयो जने वदन्वानि तन्मसि अस्मिन् महतिर्णवन्तरिक्षे भवाधि तेकागुं सहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः तेकागुं सहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः। एकागुंसहस्रयोजने वदन्वानि तन्मसि जे वृक्षे कुशपिञ्जरानीलग्रीवाभिलोहिताः एकागुंसहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखाशः कपर्दिनः एकागुंसहस्रयोजने वदन्वानि तन्मसि जे पथां पथिरक्षय ऐलवृता आयुर्दुदः एकागुंसहस्रयोजने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति सृगास्तानि कङ्गिणः एकागुंसहस्रयोजने वदन्वानि तन्मसि जेन्ये कोऽपि विदन्ति पात्रे कुपिपतो जनान्न एकागुंसहस्रयोजने वदन्वानि तन्मसि जयेतावन्तश्च भूयागुंसदिशो रुद्रावितस्तिरे एकागुंसहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजे काम्पर्कमिकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोजस्नो द्वेषितमेकाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे काम्पातैकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोजस्नो द्वेषितमेकाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे कामन्नमिकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोजस्नो द्वेषितमेकाञ्जम्बे दद्मः। ॐ स्वः ॐ भुवः ॐ भूः।